ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ नवमोऽध्यायः। ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालाम् पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ ऋषिरुवाच। I think Raja uvacha after the Rishi. Rajovach. Raja uvacha, no, Rishi uvacha. Because we are in the Okay. 13th shloka. Yeah. Gita ji. Followed by Sonalaji and then Venukaji can do. अथ नवमोऽध्यायः ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणामिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ ऋषिरुवाच। अथ नवमोऽध्यायः ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः निजबाहुदण्डैः बिभ्राणमिन्दोशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ ऋषिरुवाच। ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ ऋषिरुवाच। Last person is Aravinji. ॐ ध्यानम् बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ Rishiruvacha. ऋषिरुवाच। Shloka number 13. छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः। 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 छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः।
छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरा छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा तामप्यस्य द्विधा चक्रे चक्रे नाभिमुखा गताम् तामप्यस्य द्विधा चक्रे चक्रे नाभिमुखा गताम् तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा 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 गताम् तामप्यस्य Okay. Yes, Sharan. तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् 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 छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रे नाभिमुखा गताम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् This chapter is the destruction of Nishumba Vadha. So the fight between Devi and Nishumba, the previous shloka which we saw. So Devi, she cuts with her sword the Nishumba's astra, shastra. Now, Chinne Charmani Kadgecha, when they Kadga the sword and Charma the shield, which has got 8 moons, Ashtachandrakam Charma, when it was cut, and when it was cut, then Shaktim Chikshepa Saha Suraha Shaktim Chikshepa, then that Asura Nishumbat he threw Shakti is javelin. Then Tamapi Abhimukhagatam, that Abhimukhagatam is that which coming towards. That also Tam Shaktimapi Asya, that is of his Devi Chakrena Dvida Chakre
She cut that also into two. Ida Chakre Devi. In shloka number 14. Kopadmato nishumbhota shulam jagrahadanavah. Kopadmato nishumbhota shulam jagrahadanavah. कोपाद्मातो निशुम्भोऽथ शूलं जग्राहदानवः कोपाद्मातो निशुम्भोऽथ शूलं जग्राहदानवः कोपाध्मातो निशुम्भोऽथ शूलं जग्राहदानवः कोपाध्मातो निशुम्भोऽथ शूलं जग्राहदानवः Here also not jagraha, jagraha. There is no. Oh, sorry, jagraha. It's correct. Yeah, sorry, Kshimita. Please correct. Please chat. Jagraha. Okay. I thought it is like the previous one, jagraha. It is jagraha only. It's correct only. Please continue. Yes, Renukaji. कोपात्मातो निशुम्भोत शूलं जग्राह दानवः कोपात्मातो निशुम्भोत शूलं जग्राह दानवः कोपाद्मातो निशुम्भोऽथ शूलं जग्राहदानवः कोपाद्मातो निशुम्भोऽथ शूलं जग्राहदानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् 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 आयान्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आयान्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् Is it ayatam or ayantam? What is there near the book? Aya, half na is there. Ayantam. Aya in half na and tam. Okay, Pata Veda is the ayantam. Ayatam, if footnote he has given. Ayatam or ayantam, both are there. Who is coming now? Taji. Okay. Kopadmato nishumbhotha shulam jagrahadaanavah आयातं मुष्टिपातेन देवी तच्छाप्यचूर्णयत् कोपाद्मातो निशुम्भोत शूलं जग्राहदानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् कोपाद्मातो निशुम्भोऽथ शूलं जग्राहदानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् कोपाध्मातो निशुम्भोऽथ शूलं जग्राहदानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् कोपाध्मातो निशुम्भोऽथ शूलं जग्राहदानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् कोपात्मातो निशुम्भोत शूलं जग्राह दानवः आयान्तं मुष्टिपातेन देवी तच्छाप्यचूर्णयत् कोपात्मातो निशुम्भोत शूलं जग्राह दानवः
आयान्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् कोपाध्मातो निशुम्भोऽथ शूलं जग्राह दानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् कोपाध्मातो निशुम्भोऽथ शूलं जग्राह दानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् Next, நான் Yeah, last. சொல்லலாமா? Come on, Nikita, let's see. கோபாத் कोपाद्मातो निशुम्भोध शुम्भोध शूलं जग्राहदानवः आयातं मुष्टिपातेन देवी तच्छाप्य शूर्णयत् कोपाद्मातो शुम्भोध शूलं जग्राहदानवः आयातं मुष्टिपातेन देवी तच्छाप्य चूर्णयत्. So Kopadmatah Nishumbaha, who is Kopadmataha, Kopena Dmataha, one who is full of anger, Nishumba. Then he Shulam Jagraha, he threw Shulam Jagraha, he threw Shulam, Danavaha, means that Daityaha, Nishumbaha, Suraha, he threw Shulam. Then that also Devi Ayatam Tamapi Mushtipatana. Mushtipata is blow by one. Mushti is by with the blow, with giving a blow, using a fist. That also she pulverized. Achurnayat. She powdered the. Then 15th. Avidhyat gadam sopi chikshe pachandikam prati. Avidhyat gadam sopi chikshe pachandikam prati. आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति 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 आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति. Next person who is arranging. आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति आविद्यात गतां सोऽपि चिक्षेप चण्डिकां प्रति आविद्यात गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता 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 सापि देव्यास्त्रिशूलेन भिन्ना भस्मत्वमागता सापि देव्यास्त्रिशूलेन भिन्ना भस्मत्वमागता सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता
सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता Ayantam would be proper grammatically, but anyway, ayatam also is given. I'm just analyzing that. Anyway, that is given as it is, we will take. But Sharanji, Grammat- till now we have not actually faced even one actual typo mistake in Gita Press book, is it? Grammatically, ayantam would be proper. Otherwise, ayat tam, one more takara, if it is a grammatically. I'm just thinking I may be wrong also, but shula, taking that to be a pullinga, ayantam shulam devi shepa. Grammatically, that is correct. Ayatam, I don't see. Ayatam or ya plus ta pratyaya. Possible. Ayatam tam shulam. This is also possible. Yeah. This is also possible. Ayatam. The different pratyaya. Ya plus ta pratyaya, ayatam. If we take it as a shatranta, then ayantam. I think that is why he has given two forms. Shantaji, I think you must be able to follow what I'm saying. Ayantam is shatranta, present participle. Ayata is past participle. So in that case, both are fine. Yes. There is no typo. I was just thinking it is Pata Beda. Both are correct only. But we have not seen any actual typo till now. No mistakes. Yes. No mistake. Only Pata Bedas are there. But you stick to only one. Yeah, Follow Gita Press. that is why I'm first. asking. That's why I'm asking. So many books are there. Follow Gita Press. Many follow Gita Press. That is universal. So you can follow Gita Press. Okay. Avidhyatha gadam sopi chikshepa chandikam prati sapi devya trishulena binna bhasmattvamagata. आविद्याथ गदां सोऽपि चिक्षेप Vidya. चण्डिकां It is not vidya. Vidya is different with dhatu. Here vid is to pierce. That meaning is different. विद्यत् Alpa prana means vidya with jnane. With Okay. to pierce. So Mahaprana, you have to just give more emphasis on that. There is a Ah, Pata Beda Huh? there is a Pata Beda even in this one, this word. Okay. What is the part of this? One more dakara will be there. No, it's Athadaya. Oh, okay. Ata adaya. Yes. Adaya, having da to give adaya taken, having taken. That meaning is okay. That part Veda also is. It's okay. That's fine. Okay. आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्यां त्रिशूलेन भिन्ना भस्मत्वमागता आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्यां त्रिशूलेन भिन्ना भस्मत्वमागता आविद्याथ गतां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्यास्त्रिशूलेन भिन्ना भस्मत्वमागता आविद्याथ गतां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्यास्त्रिशूलेन भिन्ना भस्मत्वमागता आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता
आविद्यात गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता आविद्यात गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता. So avidya or adaya both are correct only, same meaning. How saha, that is Nishumbaha, Gadam avidya or adaya, having taken that gada, then Chikshepa, he threw towards Chandika. Avidya is whirling with the dhatu, whirling. Adaya means had taken. So meaning doesn't change. So he threw towards the Chandika. Chandika amprati Chikshepa threw. Then Devi also, the Devi, Sapi, that also, Gada also, Trishulena, Devi, she just broke that, and Basmatvam Agata, she made it, Basmatvam is powder, she powdered them, Basmatvam Agata, Gada, which the Nishumba threw at her. Tataf Parashuhastam Tam Tataf Parashuhastam Tam Ayantam Daityapungabam Tataf Parashuhastam Tam Ayantam Daityapungabam. ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् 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 ततः परशुहस्तन्तम् आयान्तं दैत्यपुङ्गवम् ततः परशुहस्तन्तमायान्तं दैत्यपुङ्गवम् ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले आहत्य देवी बाणौघैरपातयत भूतले आहत्य देवी बाणोघैरपातयत भूतले आहत्य देवी बाणोघैरपातयत भूतले आहत्य देवी बाणौघैरपातयत भूतले आहत्य देवी बाणौघैरपातयत भूतले आहत्य देवी बाणौघैरपातयत भूतले आहत्य देवी बाणौघैरपातयत भूतले. Don't pass. Then rapatayata, there is no word. Bhanavghair, then passing apatayata putale is fine. Otherwise, chant complete together. Okay. You cannot pass after Bhanavghair. Okay. Continue. Right. आहत्य देवी बाणौघैः अपातयत भूतले. This is correct, no? Bhanavghair also, it's okay. If it just fits in chanting, you can do Bhanavghair, then apatayata putale. That is also is okay. Bhanavghair also you can say. Right. आहत्य देवी बाणौघैरपातयत भूतले आहत्य देवी अपातयत भूतले आहत्य देवी बाणौघैरपातयत भूतले ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी भानौघैरपातयत भूतले. ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम्
आहत्य देवी बाणोगैरपातयत भूतले ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणोगैरपातयत भूतले ततः परशुहस्तं तम् आयन्तं दैत्यपुङ्गवम् आहत्य देवी बाणौर्घैरपातयत भूतले ततः परशुहस्तं तम् Ayantam. Okay. आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौर्घैरपातयत भूतले ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवि बाणोगैरपातयत भूतले ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवि बाणोगैरपातयत भूतले ततः परशुहस्तन्तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले ततः परशुहस्तन्तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले So Devi Bana Augaihi, host of Banas. Apatayata tam apatayata kam Daitya Pungavam, Daityanam Pungava, the greatest of Daitya, who is the Deshumba, who came Ayantam tam, who came with Parashu in his hand. Parashu astam tam Devi Apatayata, who was holding Parashu, axe in his hand. So Devi fell her by her host of arrows on the Bhutale, on the ground. Next shloka, 17. Tasmin nipatite bhumau nishumbhe bhima vikrame. Tasmin nipatite bhumau nishumbhe bhita vikrame. Bhima vikrame. तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे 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 तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययो हन्तुमम्बिकाम्. भ्रातर्यतीव संक्रुद्धः प्रययो हन्तुमम्बिकाम्. भ्रातर्यथीव संक्रुद्धः प्रययो हन्तुमम्बिकाम् भ्रातर्यतीव संक्रुद्धः प्रययो हन्तुमम्बिकाम् भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम्
भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् भ्रातर्यतीव संगृप्तः प्रययौ हन्तुमम्बिकां भ्रातर्यतीव संगृद्धः प्रययौ संक्रुद्धः हन्तुमम्बिकां संगृद्धः प्रययौ संक्रुद्धः संगृद्धः प्रययौ संगृद्धः प्रययौ हन्तुमम्बिकाम् तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययो हन्तुमम्बिकाम् तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययो हन्तुमम्बिकाम् तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययो हन्तुमम्बिकाम् तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातयतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातरतीव संक्रुद्धः भ्रातर्यतीव I know. I made a mistake. भ्रातर्यतीव संक्रुद्धः प्रययो हन्तुमम्बिकाम् तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संगृद्धः प्रययौ हन्तुमम्बिकां तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संगृद्धः प्रययौ हन्तुमम्बिकाम् सतिसप्तमी भूमौ निपतिते तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे निशुम्भ भ्रातरी निशुम्भे भीमविक्रमे भूमौ निपतिते then संक्रुद्धः प्रययौ तः we have to supply Shumbha having seen Nishumba the brother Bratari plus Atiba Bratariyativa having seen the brother who is Bhima Vikrama great valorous fighter having fell on the ground then Sankruddha then his brother Shumba not mentioned we have to supply Ambika Mantum Prayayau so he to kill Ambika Prayayau he moved forward then the next shloka सरतस्तस्तथा युद्धैर्गृहीतपरमायुधैः सरतस्तस्तथा युद्धैर्गृहीतपरमायुधैः सरतस्तस्तथा युज्यैर्गृहीत तथात्युच्चैर् तथात्युच्चैः तथात्युच्चैर् okay. सरतस्तस्तथात्युच्चैर्गृहीत परमायुधैः सरतस्तस्तथात्युच्चैर्गृहीत परमायुधैः सरथस्थस्थात्युच्चैर्गृहीतपरमायुधैः सरथस्थस्थात्युच्चैर्गृहीतपरमायुधैः सरथस्थस्थात्युच्चैर्गृहीत
गृहीतपरमायुधैः सरथस्थस्थात्युच्चैर्गृहीतपरमायुधैः सरथस्थस्थथात्युच्चैर्गृहीतपरमायुधैः सरथस्थस्थथात्युच्चैर्गृहीतपरमायुधैः सरथस्तस्थात्युच्चैर्गृहीतपरमायुधैः सरथस्तथात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभो नभः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभो नभः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ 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 नभः सरतस्तस्थात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभो नभः सरथस्तस्थात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः सरथस्तस्थात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः सरथस्थस्थात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः सरथस्थस्थात्युच्चैर्गृहीतपरमायुधैः व्याप्याशेषं बभौ नभः सरथस्थात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः सरथस्थात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः सरथस्थस्थात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः सरथस्थस्थात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः सरथस्तथात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः सरथस्तथात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः रतस्थः रते तिष्ठति इति रतस्थः the one who is seated the chariot
Kaha, the Chumbaha. So Grigita Paramayudaihi, Paramayuda holding great weapons and which are Atyuchagi, very long, great weapons, and who is Ashtabhihi Bujaihi with in his 8 hands. And the weapons which are incomparable, Atulaihi. Then he pervaded Vyapya Ashesham Nabaha. Nabaha is sky. Napumsakalinga, Nabaha, Nabasi, Nabams, pervading the entire sky. Babau, he shine, is shown. Babau. Tamayantam Samalokya Devi Shankhamavadayat. Tamayantam Samalokya Devi Shankhamavadayat. तमायान्तं समालोक्य देवी शङ्खमवादयत् तमायान्तं समालोक्य देवी शङ्खमवादयत् तमायान्तं समालोक्य देवी शङ्खमवादयत् तमायान्तं समालोक्य देवी शङ्खमवादयत् Renukaji. तमायान्तं समालोक्य देवी शङ्खमवादयत् तमायान्तं समालोक्य देवी शङ्खमवादयत् तमायान्तं समालोक्य देवी शङ्खमवादयत् तमायान्तं समालोक्य देवी शङ्खमवादयत् तमायान्तं समालोक्य देवी शङ्खम् अवादयत् तमायान्तं समालोक्य देवी शङ्खम् अवादयत् ज्या शब्दं चापि धनुषश्चकारातीव दुस्सहम् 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 ज्या शब्दं चापि धनुषच्चकारातीव दुस्सहम् ज्या शब्दं चापि धनुषच्छकारातीव दुस्सहम् तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्या शब्दं चापि धनुषश्चकारातीव दुस्सहम् तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्या शब्दं चापि धनुषश्चकारातीव दुस्सहम् तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्या शब्दं चापि धनुषश्चकारातीव दुस्सहम् तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्या शब्दं चापि धनुषश्चकारातीव दुस्सहम् तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्या शब्दं चापि धनुषश्चकारातीव दुस्सहम् तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्या शब्दं चापि धनुषश्चकारातीव दुस्सहम् ज्या, it तमायान्तं is ज्या शब्दं, not ja shabdam, ज्या. ज्या
तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्य- ज्याय ज्याय शब्दं करेक्ट ज्याय शब्दं चापि Jyaya Shabdam. Where is ज- Jyaya? Yeah, you don't supply. Jya only. ज्या शब्दं चापि धनुष चकारातीव दुस्सहम् तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषश्चकारातीव दुःसहम् तमायान्तं समालोक्य देवी तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषश्चकारातीव दुःसहम् तमायान्तं समालोक्य देवी शङ्खम् अवादयत् ज्याशब्दं चापि धनुष चकारातीव दुस्सहम् समायान्तं समालोक्य देवी शङ्खम् अवादयत् ज्याशब्दं चापि धनुषश्चकारातीव दुस्सहम् Jya Shabdam already we have seen. Jya Shabda, the sound made with the bow. Jya is the twang of the bow, Shabdam, bowstring. So Tam Ayantam Samalokya, having seen Shumba coming, then Devi Shankam Avadayata, she blew her conch, and also she made sound with the bowstring. Danushaha Jya Shabdam, also she did Chakara. And that was Dussaham, Dukkena Sodum Shakyam, was very difficult to listen, difficult to bear that sound. पूरयामास ककुभो निजघण्टा स्वनेन च पूरयामास ककुभो निजघण्टा स्वनेन च पूरयामास ककुभौ निजघण्टास्वनेन च पूरयामास ककुभौ निजघण्टास्वनेन च पूरयामास ककुभो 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 निजघण्टा स्वनेन च पूरयामास ककुभो निजघण्टा स्वनेन च समस्तदैत्यसैन्यानां तेजो वधविधायिना समस्तदैत्यसैन्यानां तेजो वधविधायिना समस्तदैत्यसेनान्यां तेजो वधविधायिना समस्तदैत्यसेनान्यां तेजो वधविधा Sainya. सैन्यानां तेजो वधविधायिना समस्तदैत्यसैन्यानां तेजोवधविधायिना समस्तदैत्यसैन्यानां तेजोवधविधायिना समस्तदैत्यसैन्यानां तेजोवधविधायिनां समस्तदैत्यसैन्यानां तेजोवधविधायिना समस्तदैत्यसैन्यानां तेजोवधविधायिना समस्तदैत्यसैन्यानां तेजोवधविधायिना समस्तदैत्यसैन्यानां तेजोवधविधायिना समस्तदैत्यसैन्यानां तेजोवधविधायिना पूरयामास ककुभो निजघण्टा स्वनेन च समस्तदैत्यसैन्यानां तेजो वधविधायिना पूरयामास ककुभौ निजघण्टास्वनेन च
समस्तदैत्यसैन्यानां तेजोवधविधायिना पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिनां पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजो वधविदायिना पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजो वधविदायिना Kakub, Kakub is Kakub Shabda. I think we have seen Kakub. Kakub is directions. So Purayamasa, she filled all the directions. Devi, because your previous shloka onwards, Devi is talked about. Nijaganta Swanenacha, by her Nijaganta, by her own, that is Ganta, the bell. The sound of the bell, she filled the entire quarters, directions. Then Samasta Daitya Sainyana, the entire armies, Tejo, that caused, Tejo Vadavidayina, it's a nice word. Tejo Vadavidayin Shabda, Nakaranta Shabda. Tejo Vadavidayina Tritiya by destroying, causing the destruction of Vada, destruction of Tejas, brilliance, the Tejas. So that a valor of the armies. So by destroying the valor of the army, there's a sound fill the entire quarters. The meaning. Tata simho mahanadaistyajite bhamahamadaihi. Tata simho mahanadaistyajite bhamahamadaihi. ततः सिंहो महानादैस्त्याजितेभ्यमहामदैः ततः सिंहो महानादैस्त्याजितेभ्यमहामदैः ततः सिंहो महानादैस्त्याजितेभमहामदैः ततः सिंहो महानादैस्त्याजितेभमहामदैः ततः सिंहो महानादैस्त्याजिते भमहामदैः ततः सिंहो महानादैस्त्याजिते भमहामदैः ततः सिंहो महानादैस्त्याजिते भमहामदैः ततः सिंहो महानादैस्त्याजिते भमहामदैः ततः सिंहो महानादैस्त्याजितेभ्यमहामदैः ततः सिंहो महानादैस्त्याजितेभ्यमहामदैः पूरयामास गगनं गां तथैव दिशो दश पूरयामास गगनं गां तथैव दिशो दश पूरयामास गगनं घां तथैव दिशो दश पूरयामास गगनं घां तथैव दिशो दश पूरयामास गगनं गां तथैव दिशो दश
पूरयामास गगनं गां तथैव दिशो दश पूरयामास गगनं गां तथैव दिशो दश पूरयामास गगनं गां तथैव दिशो दश पूरयामास गगनं गान् तथैव दिशो दश पूरयामास गगनं गान् तथैव दिशो दश पूरयामास गगनं गान्ततैव दिशो दश पूरयामास पूरयामास गगनं गां तथैव दिशो दश ततः सिंहो महानादैस्त्याजिते महामदैः पूरयामास गगनं गां तथैव दिशो दश गीताजी Yes. और on mute. ततः सिंहो महानादैस्त्याजितेभ्यमहामदैः पूरयामास गगनं गां तथैव दिशो दश ततः सिंहो महानादैस्त्याजितेभ्यमहामदैः पूरयामास गगनं गां तथैव दिशो दश ततः सिंहो महानादैस्त्याजिते भव महामदैः पूरयामास गगनं गां तथैव दिशो दश ततः सिंहो महानादैस्त्याजिते भमहामदैः पूरयामास गगनं गां तथैव दिशो दश ततः सिंहो महानादैस्त्याजिते महामदैः पूरयामास गगनं गां तथैव दिशो दश ततः सिंहो महानादैस्त्याजिते महामदैः पूरयामास गगनं गां तथैव दिशो दश ततः सिंहो महानादैस्त्याजिते भमहामदैः पूरयामास गगनं गान् तथैव दिशो दश ततः सिंहो महानादैस्त्याजिते भमहामदैः पूरयामास गगनं गान् तथैव दिशो दश ततः सिंहो महानादैस्त्याजिते महामदैः पूरयामास गगनं गान्ततैव दिशो दश ततः सिंहो महानादैस्त्याजिते महामदैः पूरयामास गगनं गान्ततैव दिशो दश ततः सिंह देव्याः वागनं सिंह महानादैः त्याजितेव महामदैः त्याजित इब is elephant गुणसन्धि त्याजित plus इब त्याजितेव इब महामदैः mahamada of the elephants tyajite destroyed. What that nada, the sound produced by the lions, the lion, sorry, not lions, only one. Then gaganam puraya masa filled the entire gaganam space and also the 10 directions puraya masa filled the sky. Gam is bhumi and also 10 directions. Gaganam Prithvi and Dasho Disha Purayamasa, that sound, Mahanada. Next shloka. Tatakhali samutpatya gaganam kshmamatadayat. Tatakhali samutpatya gaganam kshmamatadayat. ततः काली समुत्पत्य गगनं क्ष्मामताडयत् ततः काली समुत्पत्य गगनं क्ष्मामताडयत् Kshmam atadayat, kshmamatadayat. Kshma is Bhumi, Prithvi. Okay. ततः काली समुत्पत्य गगनं क्ष्मामताडयत् ततः काली समुत्पत्य गगनं क्ष्मामताडयत् ततः काली समुत्पत्य गगनं क्ष्मामताडयत्
ततः काली समुत्पत्य गगनं क्ष्मामताडयत् ततः काली समुत्पत्य गगनं क्ष्मामताडयत् ततः काली समुत्पत्य गगनं क्ष्मामताडयत् ततः काली समुत्पत्य गगनं श्माम् अताडयत् ततः काली समुत्पत्य गगनं श्माम् अताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः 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 ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः ततः काली समुत्पत्य गगनं क्ष्मापताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः ततः काली समुत्पत्य गगनं क्ष्माम् अताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः ततः काली समुत्पत्य गगनं क्ष्माम् अताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः Then Kali Gaganam Samutpatya flew up the sky and Kshmam falling. Then she Atadayat Kshmam Prithvi. She struck the Prithvi, hit the Prithvi with her hands, Karabhyam. Then the sound which produced Tan Taninadena Praksvaraha Te Praksvaraha, all the previous sounds. Te Tirogitaha, the sound which she made by beating the earth, Prithvi, that silenced all the other sounds.
Tirohitaha covered, silenced. Attaṭaha samashibam shivaduti chakaraha. Attaṭaha samashibam shivaduti chakaraha. अट्टाटहासमशिवं शिवधूती चकारः अट्टाटहासमशिवं शिवधूती चकारः अट्टाटहासमशिवं शिवदूती चकारः अट्टाटहासमशिवं शिवदूती चकारः अट्टाटहासमशिवं शिवधूती चकारः अट्टाटहासमशिवं शिवधूती चकारः अट्टाट्टहासमशिवं शिवदूती चकारः अट्टाट्टहासमशिवं शिवदूती चकारः अट्टाटहासमशिवं शिवधूतिचकारः अट्टाटहासमशिवं शिवधूतिचकारः तैः शब्दैरसुरास्त्रे सुशुम्भः कोपं परं ययौ तैः शब्दैरसुरास्त्रे सुशुम्भः कोपं परं ययौ तैशब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ तैशब्दैरसुरास्त्रेषु शुम्भः कोपं त्रेषुष् तैशब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ replace Visarga by Sakara. Atresuhu, you can pause, you can say no problem. Taishabdairasuraastresuhu Shumbhak Kopam Param Yayo Atava Taishabdairasuraastresu Shumbhak Kopam Param Yayo. Any one you can do. Yeah, okay. तैशब्दैरसुरास्त्रे शुम्भः कोपं परं ययौ तैशब्दैरसुरास्त्रे शुम्भः कोपं परं ययौ तैशब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ तैशब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ तैशब्दैरसुरास्त्रे सुशुम्भः कोपं परं ययौ तैशब्दैरसुरास्त्रे सुशुम्भः कोपं परं ययौ तैशब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ तैशब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ अट्टाटहासमशिवं शिवदूती चकारः तैशब्दैरसुरास्त्रे सुशुम्भः कोपं परं ययौ अट्टाटहासमशिवं शिवधूती चकारः तैशब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ अट्टाटहासमशिवं शिवधूती चकारः तैशब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ अट्टाट्टहासमशिवं शिवदूती चकारः तैशब्दैरसुरास्त्रे शुम्भः कोपं परं ययौ अट्टाट्टहासमशिवं शिवदूती चकारः तैशब्दैरसुरास्त्रे शुम्भः कोपं परं ययौ अट्टाटहासमशिवं शिवधूती चकारः तैशब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ अट्टाटहासमशिवं शिवधूती चकारः तैशब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ अट्टाट्टहासमशिवं
अट्टहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रे सुशुम्भः कोपं परं ययौ अट्टाट्टहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रे सुशुम्भः कोपं परं ययौ अट्टाटहासमशिवं शिवधूतिचकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ अट्टाटहासमशिवं शिवधूतिचकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ शिवदूती देवी शिवदूती चकार attatahasam ashivam chakara. She made a sound which is attatahasam ashubham. Ashibam is ashubham, inauspicious, roaring she did. Taigi shabdehi asuraha tresuhu. They were frightened. Tresuhu, traidatu. Frightened by hearing the sound, and Shumbaha became very angry. Kopaham param yayo, param kopam yayo, became very angry. Duratmam stishtati vyajharambika yada. Duratmam stishtati vyajharambika yada. दुरात्मं तिष्ठतिष्ठेति व्याजहाराम्बिका यदा दुरात्मं तिष्ठतिष्ठेति व्याजहाराम्बिका यदा दुरात्मांस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा Duratmam, Did you mam, say? not mam. Okay. दुरात्मंस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा Duratman become Duratmam. It is Sambodhana. A Duratman. Duratman becomes Anuswara, Sandhi. Hey Duratman, Tishta Tishta, wait. Okay, please continue. Next person. दुरात्मं तिष्ठतिष्ठेति व्याजहाराम्बिका यदा दुरात्मस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा दुरात्मंस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा दुरात्मंस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तिष्ठेति व्याजहाराम्बिका यदा तिष्ठेति व्याजहाराम्बिका यदा Tada Jayetyabhigitam Devairakashasamstitaihi. Tada Jayetyabhigitam Devairakashasamstitaihi. तदा जयेत्यभिहितं देवैराकाशसंस्थितैः तदा जयेत्यभिहितं देवैराकाशसंस्थितैः तदा जयेत्यभिहितं देवैराकाशसंस्थितैः तदा जयेत्यभिहितं देवैराकाशसंस्थितैः तदा जयेत्यभिहितं देवैराकाशंस्थितैः तदा जयेत्यभिहितं देवैराकाशसंस्थितैः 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 Duratmam Stishtati Vyajharambika Yada. Tada Jayetyabhigitam Devairakashasamstitaihi. दुरात्मं तिष्ठतिष्ठेति व्याजहाराम्बिका यदा
तदा जयेत्यभिहितं देवैराकाशसंस्थितैः दुरात्मंस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः दुरात्मंस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं दैत्यराकाशसंस्थितैः दुरात्मंस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः दुरात्मंस्तिष्ठति व्याजहाराम्बिका यदा तदा जयत्यभिहितं देवैराकाशसंस्थितैः दुरात्मंस दुरात्मंस्तिष्ठ दुरात्मंस्तिष्ठति व्याजहाराम्बिका यदा तदा जयत्यभिहितं देवैराकाशसंस्थितैः दुरात्मंस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः दुरात्मंस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं संस्थितैः दुरात्मं तिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः दुरात्मं तिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः यदा अंबिका ए दुरात्मन् तिष्ठ इति व्याजहार तदा आकाशसंस्थितैः देवैः जय इति अभिहितम्. That is when the Devi Vyajahara means told, spoke. Tishta ye duratman, dushtatman. Stop, when she told. Then the Devas, Akasha Samsitaha, who were in the sky, Akashe Samsitaha, in the sky, Devas, Jaya iti, they also said, Jaya iti abhigitam. They said Jaya abhigitam uktavantaha. Jaya iti abhigitam. Be victorious to Devi iti they shouted. Last shloka of this class, 25. So that we will stop. Shumbhe nagatya shaktirmukta jvalati bhishana. Shumbhe nagatya shaktirmukta jvalati bhishana. शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा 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 आयान्ति वह्निकूटाभासा निरस्ता महोल्कया. आयान्ति वह्निकूटाभासा निरस्ता महोल्कया.
आयान्ति वह्निकूटाभासा निरस्ता महोल्कया आयान्ति वह्निकूटाभासा निरस्ता महोल्कया आयान्ति वह्निकूटाभासा निरस्ता महोल्कया आयन्ति वह्निकूटाभासा निरस्ता महोल्कया आयान्ति आया sorry आया- आयान्ति आयान्ति वह्निकूटाभा सा निरस्ता महुल्कया आयान्ति वह्निकूटाभा सा निरस्ता महुल्कया आयान्ति वह्निकूटाभासा निरस्ता महोल्कया आयान्ति वह्निकूटाभासा निरस्ता महोल्कया आयान्ति वह्निकूटाभा सा निरस्ता महोल्कया आयान्ति वह्निकूटाभा सा निरस्ता महोल्कया शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभासा निरस्ता महोल्कया शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभा सा निरस्ता महोल्कया शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभा सा निरस्ता महोल्कया शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभासा निरस्ता महोल्कया शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभासा निरस्ता महोल्कया sorry Maholkaya, correct or not? Magati cha ulka, is meteor, like a meteor, fire, big ball of fire. wow Yes. शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयन्ति वह्निकूटाभा सा निरस्ता महुल्कया शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयन्ति वह्निकूटाभा सा निरस्ता महोल्कया शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभासा निरस्ता महोल्कया शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभासा निरस्ता महोल्कया शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभा सा निरस्ता महोल्कया शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभा सा निरस्ता महोल्कया Ayan, it is not ayati, ayanti, it is dirgha also. Ayanti, okay, don't say ayanti or ayati, because they are stealing a shabda. Ayanti, ti dirgha also. Okay. Shumbena agatya, ya shakti, the shakti agatya, that the Shumba, ya shakti mukta by Shumbena, the shakti the spear which the Shumba released, that came, oh, Jwala Atibhishana with shining, Atibhishana, fierce, terribly shining, it came, that Ayanti, that's why she's stealing the Jwala Atibhishana, fiercely Jwala shining, the spear shining like mass of fire. Atibhishana, Ayanti, Vanikutaba, Kuta, Abha is shining, Kuta is huge mass, Vanikutaba, huge mass of fire, which is very fierceful, shining, flaming, Jwala Atibhishana.
Sa Maholkaya Nirasta. That Devi by Maha Ulkaya, Magaticha Ulka, by huge ball of a meteor. By that she Nirasta, she drove it away. Nirasta, or she removed, she destroyed. Nirasta. 25 shlokas, 40 or something or that. You will see. If possible, if you are available, we can meet on Sunday. Weekly, we do 3 classes, one chapter. So we are in the 9th chapter, 10, 11, 12, 13. 4 chapters. And other chapters, I've got some 50 odd shlokas are there also. This chapter has got 42, I think. So even if you have one more class, it won't be possible to complete that. So if you are available, we can meet on Sunday at suitable time. Huh? For me also, Yes, for you. Would it be morning, Sharanji? Morning, what time? Same time, 7:45. Okay, we'll see. 8 o'clock we can meet on it. Huh? Let's see. Sure. 8 o'clock is also Sure. What about others in US? Yeah, I'm okay, Ji. Yes, Anytime. Sharanji. Okay, Ji. 8 o'clock, we'll see. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnameva Vashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om Dhanyavadaha. Dhanyawad. Dhanyawad. Dhanyawad, Sharanji. Sharanji, even Ulka means firecrackers also, right?